नान्त्वामियो भक्वये श्रियं यन्दान्दारयामि अधः कुङ्कुमविलेपनं आयने देवरायने धूर्वारोहन्त पुष्पिने राष्ट्रपुण्डरीकानि समुद्रस्य गृहायुमे यन्दस्वप्नङ्गार्धमरिद्राजोर्न कुङ्कुमविलेपनं समर्पपदः पुष्पै पूजयामि ओम गम गणपतये नमः ओम शुभकाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम गजकन्यकाय नमः ओम लंबोदराय नमः ओम निकटाय नमः ओम विघ्नराजाय नमः ओम धूम्रकेतवे नमः ओम गणार्दक्षाय नमः ओम बालचन्द्राय नमः ओम वक्रतुण्डाय नमः ओम दूर्भकन्नाय नमः ओम हेरम्बाय नमः ओम कुन्दपूर्वजाय नमः ओम सर्वसिद्धिप्रदायकाय नमः श्री महागणाधिपतये नमो नमः नानाविध परिमलपत्र पुष्पाक्षतां समर्पयामि दिव्यपरिमलधूपम् ओम गजाननाय नमः विघ्नराजाय नमः विनायकाय नमः धैवातुराय नमः धिमुखाय नमः प्रमुखाय नमः सुप्रदीपाय नमः सुकृतये नमः सुराध्यक्षाय नमः सुरारिग्नाय नमः महागणपतये नमः मान्याय नमः महाकालाय नमः महाबलाय नमः हिरम्बाय नमः लंबजटाराय नमः हस्तग्रीवाय नमः महोदराय नमः मुदुर्कटाय नमः महावीराय नमः मंगलस्वरूपाय नमः प्रमदाय नमः प्रथमाय नमः प्राज्ञाय नमः विघ्नकर्ते नमः विघ्नहन्त्रे नमः विश्वनेत्रे नमः विराटपते नमः वाक्पते नमः शृंगारणे नमः शितवत्सलाय नमः शिवप्रियाय नमः पार्वती प्रियपुत्राय नमः रुद्रा गणपतये नमो नमः नानाविध परिमलपत्र पुष्पाक्षतां समर्पयामि वरचन्द्रवेदोगण्डाढ्योगन्धवत्तमः आग्रे सर्वदेवानां धूपोऽयं प्रदर्ह्यता दिव्यपरिमलधूपमाग्रापयामि ओम वनस्पत्योर्भवे दिव्यानानागन्धे सुतंविदः आग्रे सर्वदेवानां गणपति धूपमाग्रापयामि साक्षात् दीपं दर्शयामि धूपदीपान् शुद्धाचमनीयं समर्पयामि నమస్కారం చేసుకుని కొబ్బరి కొట్టండి గణపతికి మళ్ళీ బ్లాక్ బాస్టర్ సార్ శంకరవర ప్రసాద్ మెల్తారు ఇది మనం అది కూడా మీ ఇద్దరే చేసాం మా కాకలో తప్పకుండా या बलने ध्याबला पुष्पायाश्च पुष्पिनेः बृहस्पति प्रचोदास्तानामञ्जन्त्वगम्मदः కొద్దిగా నీళ్లు ప్రోక్షణ చేసి నైవేద్యం పెట్టండి ओम भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यत्राः स्थिरैरङ्गैः सुष्ठुवागुंसस्तनूभिः वसेमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्ध्यश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नश्चार्क्ष्योरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ओम शान्ति शान्ति शान्तिः महागणाधिपतये नमः यथाशक्तिः नारिकेल अमृतनैवेद्यं समर्पयामि ओम प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पानयं समर्पयामि अस्तो प्रक्षालयामि पाद प्रक्षालयामि शुद्ध आचमनीयं समर्पयामः ताम्बूलार्धक्षतां समर्पयामि भोगे परे च कर्पूरे नागमल्लीदलेरुतं मुक्ताचोलसमायुक्तं ताम्बूलं प्रदर्ह्यताम् प्रयच्छ प्रयच्छ अलवेल मंगा पद्मावसमित्र वेंकटेश्वर स्वामी देवताये नमो नमः आवाहयामि स्थापयामि पूजयामि प्रणो देवी सरस्वती वाजे बिरवाजनेवती सरस्वत्यै नमो नमः महाधरतिमावाहयामि स्थापयामि पूजयामि आवाहयामि स्थापयामि पूजयामि औपचारिक स्नानं समर्पयामि सकल देवताये नमो नमः औपचारिक स्नानं समर्पयामि कलशेष महाविष्णुमावाहयामि तं विष्णुचक्रमे धृतान्ते देवतं समोढमस्य पाकं सुरे विष्णुमावाहयामि स्थापयामि पूजयामि महादेव्ये च विद्महे विष्णुपत्न्ये च धीमहि तन्नो लक्ष्मी प्रचोदयात् महालक्ष्मीमावाहयामि स्थापयामि पूजयामि
अध्येवता प्रत्ययदेवता सहित सकलदेवतमावाहयामि स्थापयामि पूजयामि ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं परिकल्पयामि सुवर्णनवरत्नाकजदिंहासनं समर्पयामि पादयोः पाड्यं हस्तयोः